दुर्गातिशमनी दुर्गा पद्मिनिवारिणी दुर्गमच्छेदिनी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापः दुर्गमज्ञानदा दुर्गदैत्यलोकदवानला दुर्गा दुर्गातिशमनी दुर्गा पद्मिनिवारिणी दुर्गमच्छेदिनी दुर्गसाधिनी दुर्गनाशिनी दुर्गतोधारिणी दुर्गनिहन्त्री दुर्गमापः दुर्गमज्ञानदा दुर्गदैत्यलोकदवानला अद श्री दुर्गा सप्तशती प्रथमोऽध्यायः विनियोगः। ओम प्रथम चरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदः स्वरूपम् श्री महाकाली प्रीत्यर्थे प्रथम चरित्रपाठे विनियोगः। ध्यानम् खड्गम् चक्रगदेषु चापपरिघान् शूलम्बुशोण्डिम् शिरः शङ्खम् सन्दधतीम् करे त्रिनयनाम् सर्वाङ्गभूषावृताम् नीलास्मद्युतिमास्य पाददशकाम् सेवे महाकालिकाम् यामस्तौत्सपिते हरौ कमलजो हन्तुम् मधुम् कैटभम्। ॐ नमः चण्डिकायै। ॐ ऐं मार्कण्ड्य उवाच सावर्णे सूर्यतनयो यो नः कथ्यते श्रमः निशामयतदुत्पत्तिम् विस्तरात् गदितो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णस्तनयोरवेः स्वारोचिषेन्दरे पूर्वम् चैत्रवंशसमुद्भवः सुरथो नाम राजा भो समस्ते क्षितिमण्डले अस्य पालया सम्यक् प्रजापुत्राणि पौरसान् बभूवो शत्रवो भूपाकुला विध्वंसिनस्तदा तस्य तैर्भवति युद्धम् अतिप्रबलदण्डिनः न्यूनैरपि शतैर्युद्धे कोला विध्वंसिभिर्जितः ततः स्वपुरमायातो निजदेशाधिपो भवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलम् चापहृतम् तत्रापि स्वपुरे ततः व्याजेन हृतस्वाम्यः सभ्योपतिः एकाकी हैमारुह्य जगाम गहनम् वनम् तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तस्वापदाकीर्ण मुनिशिष्योपशोभितः हस्तौ कञ्चित् कालम् च मुनिना तेन सद्गतः इतश्चेतश्च विचरन्तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वै पालितम् पूर्वम् मया हीनम् पुरम् हितम् मद्वृत्तैः सद्वृत्तैः धर्मतः पाल्यते न वा न जाने सा प्रधानो मे सूरहस्ति सदा मदः मम वैरिव संयातः कानभोगानुप्लक्ष्यते ये ममानुगता नित्यम् प्रसादधनभोजनैः अनुवृत्तिम् ध्रुवम् देद्या कुर्वन्त्यन्महेलिताम् असम्यग्व्यशीलैः कुर्वद्भिः सततम् वयम् सञ्चितः शोति दुःखेन क्षयम् कोशो गमिष्यति एतस्यान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विभ्रास्यमाभ्यासे वैश्यमेकम् ददर्शसः शवेष्टस्तेन कस्तुम्भो हेतुश्च गमनेत्रकः शोकैव कस्मात् त्वम् दुर्मना इव लक्ष्यसे इत्याकर्णवतस्तस्य भूपते प्रणयोदितम् प्रत्युवाच सतम् वैश्या प्रस्यावनतो नृपा वैश्य उवाच समाधिर्नाम् वैश्योऽहमुत्पन्नो धनिनाम् कुले पुत्रदारै निरस्तश्च धनलोभाद् साधुभिः विहीनश्च नरैर्दारै पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखे निरस्तश्चापबन्धुभिः सोऽहम् न वेद्मि पुत्राणाम् कुशलात्मिकाम् प्रवृत्तिम् स्वजनानाम् च दाराणाम् चात्र संस्थितः किम् नु तेषाम् गृहे क्षेमम् अक्षेमम् किम् नु साम्प्रताम् कथम् ते किम् नु सद्वित्ता दुर्वित्ताः किम् मे सुताः निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः येषु किम्
भवता स्नेहमनुवदनाति मानस वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोम्यवधनादि मम निष्ठुरतां मनः ये सन्त्यज्यतिसृष्ण्यहं धनुरुद्धये निराकृतः प्रतिस्वजनार्दं च हार्दिते स्वेव मे मनः इमे तन्नाभिजानामि जानन्नपि महामते यद प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते विश्वासो दौर्मनस्यं च जायते करोमि किं यन्नमनस्तेषु प्रीतिसुनिष्ठुर मार्कण्डेय उवाच ततस्तौ सहितो विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा धूतो यथा न्यायं यथार्हं तेन संविदाम् उपविष्टो कथा कास्य चक्रुतुर्वैश्य पार्थिवो राजोवाच भगवस्त्वामहं भ्रष्टो भिक्षाम्येकं वदस्वत दुःखायन मे मनसा सुचित्ताय ततां विना मम त्वं गतराज्यस्य राजाङ्गे सखिलेश्वरी जानतोऽपि यथार्यस्य किमेतन्मुनिसत्तमा अयं च निवृत्तः पुत्रे दारे भित्तेस्तथोज्झितः स्वजनेन च सन्तस्तस्ते सुहार्दे तथाप्यति एवमेष ताहं जाद्वावप्यन्तनुतदुःखितौ त्रिशिष्टदोषेऽपि विषये ममत्वा कृष्णमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्ते सा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य यन्तोर्गिसय गोचरे विषयस्य महाभाग याति चैवं पृथक् पृथक् दिवान्धा प्राणिना केचित् रात्रा बन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं किं तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणाम् मनुष्याणां च यत्तेषां तुल्यमन्यततोभयोः ज्ञानेऽपि सर्वस्यैतान् पदङ्गान् च वचञ्चुषु मोक्षादृतान् मोहात् विद्यमानानपि तथा मानुषामनुजव्याघ्राशाभिलाषा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहकर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पते महामाया हरिश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगते च चराचरम् तैसा प्रसन्ना वरदा निरां भवति मुक्तये सा विद्या परमा मुक्तेः हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति यां भवा